ॐ महामाय वेदगेय हतामया अनुसूयात्रितनया ममापायं निवारय नमो नमस्ते जगदेकनाथ नमो नमस्ते सुपवित्रगाथ नमो नमस्ते जगतामधीश नमो नमस्ते परावरेश त्वत्तोऽखिलं जातमिदं हि विश्वम् त्वमेव सर्वं परिपासि विश्वम् त्वं शक्तितो धारयसि हि विश्वम् त्वमेव भो संहारसि त्वं जीवरूपेण हि सर्वविश्वम् प्रविष्ट प्रविष्टसंज्येष्ट यशो न विश्वम् स्वतन्त्रमन्त्राखिलोकबन्धो कारुण्यसिन्धोपरभूतसिन्धो यो ब्रह्मरूपेण सृजतः शेषं यो विष्णुरूपेण च पात्यशेषं यो रुद्ररूपेश्च हन्त्यशेषं दुर्गादिरूपे शमयन्तशेषम् यो देवतारूपधरोऽसि भागम् यो वेदरूपोऽपि बिभरति यागम् योऽधीशरूपेण ददाति भोगम् यो मौनिरूपेण योगम् गायन्ति यं नित्यमशेषवेदा यजन्ति नित्यं मुनियोस्तभेदा ब्रह्मादिदेवापियं नमस्ति सर्वेऽपि ते लब्धहिता भवन्ति यो धर्मसेतुन् दृढा बिभरति नैकावतारान् समये बिभरति हत्वा खलान्योऽपि सरदो बिभरति यो भक्तकार्यं स्वममातनोति सत्वं नूनं देवदेव दत्तात्रेयो भावगम्यो समेयः ध्येयः सर्वे योगभिर् सर्वमान्य कोऽन्यस्त्राता तारकोधीष धन्यः स जल जल यो न शून्या विनिहत निज कालो यो मलो दिव्यलीला अमल विपुल कीर्ति सच्चिदानन्दमुरती व्रतनिज भज कार्ति पाश्वमो दिव्यमूर्ति भक्तानां वरदसतां च परदः पात्मानाम् दण्डस्त्रातानां भयप्रदकृतधिजां सन्न्यासिनां मोक्षदः ऋग्णानां गदः पराकृतमद स्वर्गार्थिनां स्वर्गदः स्वच्छन्दश्च वरो वदः परमुदो दद्यानो बन्धदः निजकृपाकटाक्षनिरीक्षणाद्धरति यो निज दुःखिमपि क्षणात् स वरदो वरदोषहरो हरो जयति यो यति योगिगतिः अज्ञप्राज्ञो भवति भवति न्यस्तिशो ज्ञो ज्ञप्तो भवति भवति व्यस्तधिष्ठे क्षणेन मन्त्रो मन्त्रो भवति भवति सत्कृपा धन्यो मान्यस्त्री जगति समशम्भुनात्रिक्षणेन त्वत्तो भीतो देववातोऽत्र वाति त्वत्तो भीतो भास्करोऽप्य त्वत्तो भीतो वर्षति तेन्द्रोह वा तसत्त्वो हव्यवाहवा भीतस्तत्त्वो धावति शान्तकोत्रा भीतस्तत्तोऽन्यपि तिष्ठन्ति गोत्रा मन्त्र्यो मन्त्र्योऽन्येऽपि वा शासनन्ते वान्यत्र वातिक्रमन्ते अग्निमेकं तृणं दग्धुं न वातोपि वातोऽपि तृणमादतं न शशाकत्वयार्पितम् विना तवाज्ञा न च कर्तुं समर्थो भुवने किमर्थम् करोत्यहन्ता मनुजो वशस्ताम पाषाणे कृष्णवर्णे कथमपि परिश्चिद्रहीनेन जाने मण्डोकम् जीवयस्य प्रतिहत महिमा चिन्तसच्छक्ति जाने काष्ठास्माद्युत्थवृक्षास्त्रुम् दर कुहृगाञ्जातवीतांश्च गर्भान्नूनम् विश्वम्भरेशा वसिकृतप्रया सा दन्त करोति सर्वस्य भवान्पेक्षा कथं भवोत्तस्य भवदुपेक्षा आथापि मूढप्रकरोति प्रकरोति तुच्छाम् सेवां तवो च देववेच्छाम् द्वेष्ट प्रियो वा न च तेऽपि कश्चित् त्वं वर्तसे सर्वसमोऽथ दुश्चेत् त्वामन्यथा भावयति स्वदोषान् निर्दोषतायाम् तव वेदघोषः गृह्णासिनो यस्य किचेद पुण्यम् गृह्णासिनो यस्य कचेद पुण्यम् क्रियाफलम् आस कर्तु भावम् सृजस्य विद्वेत च स्वभावात् मातुः शिशोर्दुर्गणनाशनाय न ताडिते निर्दोदया न घोषः तथा निर्गुणनुर्गणदोषयास्ते न दुष्टा हत्या दयता न दोषः दुर्गादिरूपेरमहिषासुराद्यान् रामादिरूपेरपि रावणाद्यान् अनेकहिंसादिकपापयुक्तान् चारथिवेयुक्तान् स्वपापनाशार्थमनेककल्पान् या सन्तयेतान् नियरान् कल्पान् स्वकीयमुक्तो निजशस्त्रकृत्तान् कृत्वा भवन्त्या मम यः या पापय लेभे गतिं मातृचितां दयालुः त्वत्तोपरको निजकार्यसत्ता त्वमेव नित्यं ह्यविभानमुक्तः नो कार्यम् करणं च ते परगते लिङ्गम् कला नापि ते विज्ञाता त्वमेव नान्य इति ते तत्त्वम् प्रसिद्धं श्रुते नेशस्ते जनिताधिकसम उत्तान्यकश्चा नास्ति प्रभुरदत्तात्रे यग्गुरो निजामरतरो त्वं सत्यमेको विभुः भोगार्थं श्रुदशति कोऽपि वदन्ति क्रीडार्थमित्थं परे ते केच्छाति समाप्तकामम् महिमानं नो विदुरतीतरे कोपिदं सदसध्वनिं तरथा वामास्तु मेत्कथा पन्था मे श्रुतिदर्शितस्तव पदप्राप्ते सुखन्ति वृथा सोऽनन्यभक्तोऽस्य तु पर्युपासको नित्याभियुक्तो यपवेतभेदः यत्प्रितये सो भक्त्या समर्थना तारावली तत्पदभक्तिभावना इति श्रीवासुदेवानन्दसरस्वति विरचितम् श्रीदत्तात्रेय प्रार्थना सम्पूर्णम्